साक्षान् मूल प्रमाणाय विष्णोरमित तेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। ओम श्री गुरुभ्यो नमः। हरिः ओम। यत्ते गात्रादग्निना पच्यमानादभिषोदन्यः तस्यावधावाति मा तद्भोम्यामाश्रीषन्मातृणेषु देवेभ्यस्त्वदुषद्भ्यो रातमस्तु। ये वाजिनम् परिपश्यन्ति पक्वय्यीमाहुस्तूरभिर्निर्हरेति ये चार्वातो मांसभिक्षामुपासात उतो तेषामभिगोर्तिर्न इन्वतो यन्नीक्षाणम् मांस्पचन्या उखायाया पात्राणि योष्ण आसेचनानि ऊष्मण्या पिधाना चलूनामङ्काः सूनाः परिभूषन्त्यश्वम् निक्रमाणम् निषदानम् विवर्तानम् यच्च पद्वीषमर्वातः यच्चापपौ यच्चाघासिम् जघास सर्वाता ते अपि देवेष्वस्तु मा त्वार्दिर्धानयेद्धूमगन्धर्मोखाभ्राजन्त्यभिविक्तजघ्रीः इष्टम् वीतमभिगोर्तम् वशत्कृतम् तम् देवासः प्रतिगृह्णन्त्यश्वम् यदश्वायवास उपस्तृणन्त्याधिवासय्या हिरण्यान्यस्मै सन्दानमर्वन्तम् पद्भीषम् प्रजा देवेश्वायामयन्ति यत्ते साते महासा शोक्रे तस्य पार्ष्ण्या वाकशाया वातुतोदा कृतेवता हविषो अध्वरेषु सर्वाता ते ब्रह्मणासूदयामि चतुस्त्रिंशद्वाचिनो देवबन्धोर्वङ्क्रीरश्वस्य स्वधीतिः समेति अच्छिद्रागात्रा वजना कृणोत परुष्परुरनुघुष्याविशस्त एकस्पष्टरश्वस्याविशस्ता द्वायन्तारा भवतस्तथा ऋतुः या ते गात्राणाम् ऋतुथा कृणोमिता तापिण्डानाम् प्रजोहोम्यग्नौ मात्वा तपत्प्रिय आत्मा पियन्तम् मा स्वधीतिस्तन्वा आतिष्ठिपत्रे मा ते गृध्मुरा विशस्तारिहाया छिद्रागात्राण्यसि नामिथोकः न वा ओ एतन्द्रियसे नरिष्यसि देवान् इदेषि पथिभिः सुकेभिः हरीते युञ्जापृशाति अभूतामुपास्थात् वाजीधुरिरासाभस्यान् सुगव्यम् नो वाजी स्पश्यम् पुंसः पुत्राम् उत विश्वापुषम् रजिम् अनागास्पन्नो अदितिकृणोतु क्षत्रन्नो अश्वो वनताम् भविष्मान् ॐ शान्ति शान्ति शान्तिः हरिः ॐ।